Respected viewers, we are doing 6th series Dashamahavidya Yajna. Today, Tara Yajna. Please watch and enjoy blessings of Divine Mother. Hari Om, Sri Matre Namaha. Om Sri Gurubhyo Namaha. Hari Om Gananantva Ganapati Havahe Kavim Kavina Vashravastamam Yashtarajam Brahmanam Brahmanaspata Anusambam Modibhisti Dasadanam Sri Mahaganadhipataye Namaha. Prano Devi Saraswati Vade Bhirvajanivade Dhinam Vikriyavato Sri Mahasaraswati Namaha. Gurur Brahma, Gurur Vishnu, Gurur Devo Maheshwaraha. Guru Sakshat Param Brahma Tasmai Shri Gurave Namaha. Shri Gurubhyo Namaha. Hari Om. Om Anahavam Parihavam Parivadam Parikshatam Duswapnam Duridam Tadvishadbhya Dishamyaham Anuhotam Parihotako Shakune Vyadashapuram Mragasya Srutamakshna Tadvishadbhya Dishamyaham Arate Akviraswarat Parushurastute Nivate Swabhivartadu Swastite Stuvanaspate Swasti me estu vanaspate Namasakratsade Rudraya Namo Rudraya Sakratsade Goshthamase Namaste Astu Mama Higumsi Stikasina Sivachro Namaste Astu Mama Higumsi Udgateva Shakune Samakaya Sibrahma Putrai Vasavane Shrikumsasi Swastina Shakune Astu Pratina Sumana Bhava Nori Vishwama Paradaha Yena Sapata Apade Bhavantindragnibhyamavabadha Mahetan Vasavo Rudra Aditya Upanispusham Mogranchetarvadhirajamatran Arvan Chamindra Mabuto Havamahe Yogo Jidharajidashvajidyaha Imam no Yujnam Vihavejisa Swasya Gurmo Harivo Medinantva Devim Vakapajanenta Devastam Vishwarupa Pashavo Vadanti Sano Mantre Shamurjanduhana Dhenunva Gasmanu Padustutaito Dhruvante Raja Guruno Dhruvan Devo Brahaspatihi Dhruvanta Indrashchagnischa Rashtram Dharitam Dhruvam Ayam Muhurta Shubham Muhurtostu Yashivo Nama Rupabhyam Yadevi Sarvamangala Tayos Samaswaranat Pumsam Sarvato Devangalam Shuklam Bharadharam Vishnum Shrivaranandadbhajam Prasannavadanam Dhyayet Sarvavighopashantaye Tadeva Lagnam Sudinanta Devatara Balam Chandra Balam Tadeva Vidyabalam Dayabalam Deva Lakshmi Padete Ghriram Smarami Yatra Yogeshwara Krishna Yatra Partho Dhamtharaha Tatra Shri Vidyo Bhutirdhvani Karmatal Mama Smrute Sakala Kalyana Bhagani Yatra Jayite Purushastama Jannityam Mridami Sharanam Harim Sarvada Sarvakaryeshu Nasta Desham Mangalam Yesham Hridistho Bhagavan Mangalayatanam Harihi Labhastesham Diyastesham Kutastesham Parabhavaha Yesham Indri Varashyamo Hridayastho Janardhanaha Apadapahataram Dataram Sarvasampadam Lokabhiramam Sriramam Bhuja Bhujaramamyaham Sarvamangala Mangalye Shive Sarvarthasadhike Sharanye Triyambike Devi Narayane Namostute Sri Lakshmi Narayana Bhyanamaha Uma Maheshwara Bhyanamaha Vani Hiranyagarbha Bhyanamaha Sati Varundara Bhyanamaha Arundhati Vasishtha Bhyanamaha Sri Sitarama Bhyanamaha Ishtadevata Bhyanamaha Gramadevata Bhyanamaha Kuladevata Bhyanamaha Acharya Devata Bhyanamaha Mata Pitrubhyan Namaha Sarvebhyo Mahajanebhyo Brahmanebhyo Namo Namaha Ayam Murta Shubhamurtostu Tam Rakshalya Pavitra Pavitrava Sarvavastha Angatopiva Yasmare Pundarikaksham Smashyabhyantarashtihi Pundarikaksha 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 Namaha Govindetis Dastam Govindetis Namaha Govindetis Dadhyam Sankarkanaya Namaha Vasudevaya Namaha Pradyumnaya Namaha Niruddhaya Namaha Mudrottamaya Namaha Dhokjaya Namaha Narasimhaya Namaha Chitaya Namaha Janardhanaya Namaha Upendraya Namaha Haraye Namaha Sri Krishnaya Namaha Sri Krishnavartam Bhade Namaha Prithviti Mantrasya Meru Shrushi Gurma Vedata Lalisandaha Saneti Yogaham Kipriya Saparata Devrutta Data Panchadhare Mandai Vaitramrita Dhananta Dhanma Purma Dhanamula Dhan Dustavu Travanasam Bhatanatha Nirma Purma Jyuru Jananta Rikshmanikva Upasthe Te Devi Te Divan Nadam Nadhyaya Te Dhamtharaye Vishwahe Sarvasiddhi Kimi Karno
धरात्रोदयात् अपसर्पते भूता ये भूता भूषं तय भूता विघ्नकर्तारस्ते छन्दशिवाज्ञा अपक्रामं भूतांशाः सर्वोद्धं सर्वेषां विरोधेनां यज्ञकर्मसमारभे तीक्ष्णदोष्टमहाकाय कल्पान्तः भैरवाय नमस्तुभ्यं नित्यानन्दतमरसुरीलक्ष्मीरो भद्रकामेदमो वामदों क्षेत्रपालकाय नमः आकाशाय नमः प्रणवस्य परं हर्षी परमात्मा देवता देवी गायत्री छन्दः तिष्ठन्तो भुजं शाचायते भुं फालकायते शां लोधेन ब्रह्मकर्म समारभे प्राणायामे वियोगः ॐ भूः ॐ भवः ॐ सुवः संत्रवरेण्यं भर्गो देवतीमे धियो नः प्रचोदयात् मा पोच्यो तेन संकृतं ब्रह्म भूर्भुवस्सुवः मम यजमानस्य उपात्तसमस्तदुरितक्षेत्रद्वारा श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं शुभार्थं च शुभाभ्यां शुभे शोभने अभ्युदयने मुहूर्ते श्रीमहाविष्णुराज्ञया प्रवर्तमानस्य ब्रह्मणोदति परार्धे श्वेतपराः कल्पे वैवस्वतमन्वन्तरे कलिगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भारतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णा गोदावरीयोर्मध्यप्रदेशे समस्तदेवता गो ब्राह्मण हरिहरगिरिकर्णसन्निधौ यज्ञेश्वरस्वामिदेवतासन्निधौ यागशालायाम् अस्मिन्नुत्तमानं व्यावहारिकतान्तर्माणेन प्रभवानि षष्ठिसंवत्सराणां मध्ये श्रीप्लवनामसंवत्सरे उत्तरायणे वसन्तऋतौ चैत्रमासे शुक्लपक्षे पौर्णमास्यां वासरः भौमवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण शुभलग्न शुभमुहूर्त शुभसमये एवं मनुष्यदृष्टायां शुभतिथौ श्री परमेश्वर उद्दिश्य श्री परमेश्वर प्रीत्यर्थः श्रीमान गोत्रः नामधेयः श्रीमानस्य कश्यपगोत्रोद्भवस्य हस्तानक्षत्रे जातस्य कृष्णोफर्जातस्य नामधेयस्य सह कुटुम्बस्य पूर्वाभाद्रानक्षत्रे जातस्य नल्गेम नामधेयस्य श्रवणानक्षत्रे जातस्य रोहिगेम नामधेयस्य मघानक्षत्रे जातस्य भृगुगेम नामधेयस्य सह कुटुम्बस्य आयुष्यावृद्ध्यर्थ आयुरारोग्यैश्वर्यावृद्ध्यर्थ श्रीमानस्य कश्यपगोत्रोद्भवस्य रेवती नक्षत्रे जातस्य हैथर कूपर रेनाल्ड्स नामधेयस्य सह कुटुम्बस्य पुष्यमी नक्षत्रे जातस्य विलियम रेनाल्ड्स नामधेयस्य रेवती नक्षत्रे जातस्य हेनरी रेनाल्ड्स नामधेयस्य सह कुटुम्बस्य आयुष्यावृद्ध्यर्थ आयुरारोग्यैश्वर्यावृद्ध्यर्थ श्रीमानस्य कश्यपगोत्रोद्भवस्य शुभनक्षत्रे जातस्य माइकल विलिये नामधेयस्य सह कुटुम्बस्य रोलेना नाम्यः क्रिस्टीना नाम्यः मेलिसा नाम्यः जेसिका नाम्यः थेरिसा नाम्यः स्टीफन नामधेयस्य मरिया नामधेयस्य पैट्रिक नामधेयस्य सह कुटुम्बस्य यजमानस्य आयुष्यावृद्ध्यर्थ आयुरारोग्यैश्वर्यावृद्ध्यर्थ श्रीमानस्य कश्यपगोत्रोद्भवस्य पूर्वाभाद्रानक्षत्रे जातस्य विलियम मॉरिस नामधेयस्य सह कुटुम्बस्य पूर्वाषाढानक्षत्रे जातस्य थेरिसा नाम्यः सह कुटुम्बस्य हस्तानक्षत्रे जातस्य जो नामधेयस्य सह कुटुम्बस्य हस्तानक्षत्रे जातस्य सोलेना नाम्यः सह कुटुम्बस्य उत्तरफल्गुनी नक्षत्रे जातस्य दोषा मेकहत नामधेयस्य सह कुटुम्बस्य यजमानस्य आयुष्यावृद्ध्यर्थायुरारोग्यैश्वर्यावृद्ध्यर्थः श्रीमानस्य कश्यप वेमनोलगोत्रोद्भवस्य रेवती नक्षत्रे जातस्य श्रीकान्त नामधेयस्य सह कुटुम्बस्य यजमानस्य पूर्वाषाढानक्षत्रे जातायाः शैलजा नाम्याः सह कुटुम्बस्य भरणी नक्षत्रे जातस्य जयदेव चौधरी नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य धनुष नामधेयस्य सह कुटुम्बस्य यजमानस्य कश्यप गोत्रोद्भवस्य श्रवणा नक्षत्रे जातस्य अड्रिना बेरन्सन नामधेयस्य सह कुटुम्बस्य अश्लेषा नक्षत्रे जातस्य जेफ्री बेरन्सन नामधेयस्य रोहिणी नक्षत्रे जातस्य एर्ली जूलिया फ्रेडमैन नामधेयस्य सह कुटुम्बस्य निकोलस नामधेयस्य हेनरी बेरन्सन नामधेयस्य जॉर्ज रिवर्स नामधेयस्य आश्री नक्षत्रे जातस्य यजमानस्य डोरी अर्पु नामधेयस्य सह कुटुम्बस्य यजमानस्य फ्रांस्को अर्ब नामधेयस्य सह कुटुम्बस्य आयुष्यावृद्ध्यर्थ आयुरारोग्यैश्वर्यावृद्ध्यर्थ यजमानस्य बैलेंस गोत्रोद्भवस्य अश्विनी नक्षत्रे जातस्य डोमिनिक खड़कोन नामधेयस्य सह कुटुम्बस्य ज्येष्ठा नक्षत्रे जातस्य गौरव जाजू नामधेयस्य मृगशीर्षा नक्षत्रे जातस्य शिखा जाजू नामधेयस्य श्रवणा नक्षत्रे जातस्य स्वधा जाजू नामधेयस्य सह कुटुम्बस्य पूर्वभैरव नक्षत्रे जातस्य शार्विल जाजू नामधेयस्य सह कुटुम्बस्य आयुष्यावृद्ध्यर्थ आयुरारोग्यैश्वर्यावृद्ध्यर्थ यजमानस्य कौशल गोत्रोद्भवस्य स्वाति नक्षत्रे जातस्य रुद्रेश वधेरा नामधेयस्य सह कुटुम्बस्य ज्येष्ठा नक्षत्रे जातस्य गुर्जित वधेरा नामधेयस्य रेवती नक्षत्रे जातस्य धेनुन वधेरा नामधेयस्य नरेश वधेरा नामधेयस्य प्रवीण वधेरा नाम्यः सह कुटुम्बस्य यजमानस्य आयुष्यावृद्ध्यर्थ आयुरारोग्यैश्वर्यावृद्ध्यर्थ श्रीयजमानस्य कौशल गोत्रोद्भवस्य
पूर्व फल्गुनी नक्षत्रे जातस्य मोना अरोरानामधेयस्यातः कुटुम्बस्य उत्तर फल्गुनी नक्षत्रस्य सुनील नामधेयस्य स्वाति नक्षत्रे जातस्य तारा नाम्या सह कुटुम्बस्य आयुष्य वृद्ध्यर्थ आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थ असेजमानस्य कृष्ण गोत्रोद्भवस्य कृतिका नक्षत्रे जातस्य विवर्षनगर नामधेयस्यातः कुटुम्बस्य इंग्रिड नामधेयस्य मार्टिन नामधेयस्य रोसाली नामधेयस्यातः कुटुम्बस्य यजमानस्य आयुष्य वृद्ध्यर्थ आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थ असेजमानस्य कश्यप गोत्रोद्भवस्य अनुराधा नक्षत्रे जातस्य कन्वाल डिस्एजत मनीष नामधेयस्यातः कुटुम्बस्य पुष्यमी नक्षत्रे जातस्य पाधारा नाम्यातः कुटुम्बस्य यजमानस्य आयुष्यावृद्ध्यर्थ आयुरारोग्यैश्वर्यावृद्ध्यर्थ यजमानस्य कश्यप गोत्रोद्भवस्य रोहिणी नक्षत्रे जातस्य ब्रांडी डोनियल नामधेयस्यातः कुटुम्बस्य रोहिणी नक्षत्रे जातायाः कसो लांडो थोसला नाम्यातः कुटुम्बस्य यजमानस्य कश्यप गोत्रोद्भवस्य मृगशीर्ष नक्षत्रे जातस्य दिष्टिस् हर्तनामधेयस्य चित्ता नक्षत्रे जातस्य डिडिस् हर्तनामधेयस्य सह कुटुम्बस्य यजमानस्य आयुष्यावृद्ध्यर्थ आयुरारोग्यैश्वर्यावृद्ध्यर्थ यजमानस्य कश्यप गोत्रोद्भवस्य शुभ नक्षत्रे जातस्य इमी हामिल्टन स्टीवार्ट नामधेयस्य सह कुटुम्बस्य यजमानस्य कश्यप गोत्रोद्भवस्य पुष्यमी नक्षत्रे जातस्य करीना स्टाक्विका नामधेयस्य सह कुटुम्बस्य अश्विनी नक्षत्रे जातस्य पाविल स्टाक्विच नामधेयस्य सह कुटुम्बस्य मृगशीर्ष नक्षत्रे जातस्य वादिली स्टाक्विच नामधेयस्य रेवती नक्षत्रे जातस्य डोनियल स्टाक्विच नामधेयस्य सह कुटुम्बस्य मघा नक्षत्रे जातस्य मीरा स्टाक्विका नाम्या सह कुटुम्बस्य यजमानस्य आयुष्यावृद्ध्यर्थ आयुरारोग्यैश्वर्यावृद्ध्यर्थ यजमानस्य कश्यप गोत्रोद्भवस्य चित्ता नक्षत्रे जातस्य एंड्रिस फिलिपोस नामधेयस्य सह कुटुम्बस्य अनुराधा नक्षत्रे जातस्य एलेरिया फिलिपोवा नाम्या सह कुटुम्बस्य आश्लेषा नक्षत्रे जातस्य डिमिट्रिस फिलिपोस नामधेयस्य सह कुटुम्बस्य आयुष्यावृद्ध्यर्थ आयुरारोग्यैश्वर्यावृद्ध्यर्थ यजमानस्य अनुराधा नक्षत्रे चतुर्थ चरणे जातस्य सुब्रह्मण्येश्वर आंडाल श्रीनिवास नामधेयस्य सह कुटुम्बस्य यजमानस्य आयुष्यावृद्ध्यर्थ आयुरारोग्यैश्वर्यावृद्ध्यर्थ यजमानस्य कश्यप गोत्रोद्भवस्य मघा नक्षत्रे जातस्य ब्रांडी डोमिनिल्ली नामधेयस्य आर्द्रा नक्षत्रे जातस्य सांड्रो डोमिनिल्ली नामधेयस्य अनुराधा नक्षत्रे जातस्य अवा डोमिनिल्ली नामधेयस्य पूर्वा भाद्रा नक्षत्रे जातस्य एला डोमिनिल्ली नामधेयस्य सह कुटुम्बस्य आयुष्यावृद्ध्यर्थ आयुरारोग्यैश्वर्यावृद्ध्यर्थ एतेषां यजमानानां सह कुटुम्बानां सम्भ्रातृकानां सबान्धवानां समुद्रस्त्रीबान्धवानां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुरारोग्यैश्वर्यावृद्ध्यर्थ धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थ इष्टकाम्यार्थ फल सिद्ध्यर्थ शरीरे परिपूर्ण आरोग्य लाभ सिद्ध्यर्थ मनोवांछा फल सिद्ध्यर्थ यजमानस्य एतेषां यजमानानां श्री महाकाली महालक्ष्मी मातृ स्वरूपिणी दश महाविद्या स्वरूपिणी सीता त्रिपुरसुंदरी परमेश्वरी देवता श्री दुर्गा चंडी परमेश्वरी देवता संपूर्ण निग्रह कृपा कटाक्ष फल सिद्धि द्वारा आयुष्यावृद्ध्यर्थ यजमानस्य क्रियमाण वृत्तिरीत्या क्रियमाण विविध विध व्यापार वृद्ध्यर्थ उन्नत उद्योग वृद्ध्यर्थ उन्नत व्यवसाय वृद्ध्यर्थ अलक्ष्मी परिहार द्वारा अष्टलक्ष्मी सिद्धि द्वारा यजमानस्य गृहेषु व्यापार स्थलेषु धनधान्य स्वर्ण रौप्य वस्त्र कांस्य धेनु कांचन वस्तुवान समृद्ध्यर्थ अष्टैश्वर्यावृद्ध्यर्थ चिंतित मनोरथ फल सिद्ध्यर्थ यजमानस्य नष्ट द्रव्य नष्ट राज्य प्राप्ति द्वारा नूतन द्रव्य नूतन राज्यावृद्ध्यर्थ इतोपि महदैश्वर्यावृद्ध्यर्थ दश महाविद्या अंतर्गता श्री तारा परमेश्वरी देवता संपूर्ण अनुग्रह कृपा कटाक्ष फल सिद्ध्यर्थ यथाशक्ति यजमानस्य सर्वाभीष्ट फल सिद्ध्यर्थ समस्त ग्रह दोष निवारणार्थ अधिदेवता प्रत्यधिदेवता सहित नक्षत्र पूर्वक नवग्रह मृत्युंजय दोष निवारणार्थ सर्वाभूतिपीड विहारार्थ आयुष्यावृद्ध्यर्थ आदिदेवता प्रत्यधिदेवता सहित ये ग्रहाः अरिष्टस्थानेषु स्थिताः तैस्तैः क्रियमाण करिष्यमाण वर्तमान वर्तिष्यमाण संसूचित आगामित भावित सर्वारिष्टदोषपरिहारार्थ यजमानस्य प्रचलित महादशायाम् अन्तर्दशायाम् अत्यन्त शुभफलावाप्त्यर्थ ये ग्रहाः दुःस्थानस्थिताः तेषां ग्रहाणां निवारणद्वारा शुभस्थानस्थितग्रहेभ्यः सकाशाद्यन्तं शुभफलावाप्त्यर्थ नक्षत्रपूर्वक नवग्रह मृत्युंजय देवता प्रसादित्यर्थ यजमानस्य आयुष्यावृद्ध्यर्थ आयुरारोग्यैश्वर्यावृद्ध्यर्थ अष्टैश्वर्यावृद्ध्यर्थ भगवती श्री दुर्गा चंडी परमेश्वरी तारा परमेश्वरी देवता संपूर्ण अनुग्रह कृपा कटाक्ष फल सिद्ध्यर्थ पौर्णमास्यां महापर्वणि समये यथाशक्ति योन्य ब्राह्मण सहायेन तारा महामन्त्र हवन पूर्वकम चंडी सप्तशती हवनाख्यं कर्म करिष्ये वक्रतुंड महाकाय कोटि सूर्य समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा श्री महागणाधिपतये नमः प्रार्थना पूर्वक नमस्कारान् समर्पयामि
ओम भूर्भुवस्सुवरोम इत्यग्निं प्रतिष्ठाप्य चत्वारशृङ्गात्रयोस्य पादाद्वे शीर्षे सप्तहस्तारोऽस्या त्रिधा बद्धो वृषभोरोर्वीतिमहो देवो मत्यागो अविवेशा दत्तहस्तश्चतुष्शृङ्गः सप्तदिक्को द्विशीर्षकः त्रिपात् प्रसन्नवदनः सुखासीनश्रुतिस्मृतः स्वाहान्तु दक्षिणे पार्श्वे देवीं वामे सुधां तथा बिभ्रद्दक्षिणहस्तैस्तु शक्तिमल्लं सुतं सुरभं तोमरं विदनं वामैर्घृतपात्रं धारयन् मेषारूढं जटाबद्धं गौरवर्णं महोदधं धूमध्वजं लोहिताक्षं तप्तार्तिसर्वकामदम् आत्माभिमुखमासीन देवं ध्यायेद्धुदाशनम् एष हि देवः प्रतिशो न सर्वाः पूर्वो हि जातः स उदग्धे अन्तः सभिजायमानस्य दृश्यमानः प्रत्यङ्मुखात् तिष्ठति विश्वतोमुखः हे प्राङ्मुखाग्ने मम अभिमुखो भव सुमुखो भव सुप्रसन्नो भव वरदो भव यथोक्तलित्वया विग्रहाण ॐ भूर्भुवस्सुवः सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सोदकेन प्राणिना प्रदक्षिणमग्निम्बकमूर्त्या अग्निमलङ्कृत्या सोदकेन प्राणिना प्रदक्षिणमग्निं सौरभद्रमूर्त्या अग्निमलङ्कृत्या ॐ अग्नये नमः ॐ हुतमहाय नमः हुताशने नमः कृष्णवर्त्मने नमः ॐ देवमुखाय नमः ॐ सप्तदिक्पाय नमः ॐ वैश्वानराय नमः जातवेदसे नमः बुद्धे स्वाहा सुखासमेतैते शिवस्वामिने नमः अदितेनु मन्यस्व अनुमतेनु मन्यस्व सरस्वतेनु मन्यस्व देवसवितः प्रसुवा अस्य श्रीलक्ष्मी गणपतिर्महामन्दस्य गणकर्षे चतुर्विगायत्री छन्दः श्रीमहागणपतिर्देवता गं वीदं स्वाहा शक्तिः ग्लौं कीलकं सकलकामनासिद्ध्यर्थे श्रीलक्ष्मी गणपतिर्देवता सम्पूर्णग्रहकृपाग्राक्यफलसिद्ध्यर्थे यजमानस्य सर्वजनवशीकरणद्वारा यजमानस्य व्यापारावृद्ध्यर्थे सर्वकार्य दिग्विजयितावलिद्यर्थे सर्वविघ्ननिवारणार्थे लक्ष्मी गणपतिर्देवता मूलमन्त्रहोमे नियोगः ॐ गां श्रीं ह्रीं ह्रीं गुं क्लीं ग्लीं ग्लौं गं गङ्गः ॐ गां श्रीं ह्रीं ह्रीं गुं क्लीं ग्लीं ग्लौं गं गङ्गः अत्र यवटो भूर्भुवस्सुवनिर्बन्धः ध्यानं बीजापूर्वकदेक्षुकात्मलसच्चक्रां प्रभाषोत्परपुरीक्षेत्रस्य विशालत्नगलप्रद्युत्करां भोरुहा ध्येयो वल्लभया सतत्वतुल्या स्पृष्टोज्ज्वलद्भूर्या विश्वोत्पत्तिविपत्तिसंस्थितकरो विघ्नेशैष्टात्पदः गजवदनमचिन्त्यं तीक्ष्णमुष्टं त्रिनेत्रं बृहदुदरमशेषं भूतिराजं पुराणम् अमरवरसुपूज्यं रक्तवर्णं सुरेशं पशुपतिस्तमेशं विघ्नराजं नमामि लम्पुसीत्पात्मने श्रीलक्ष्मीगणपते नमः गन्धं परिकल्पयामि स्वाहा अहम् आकाशत्पात्मने पुष्पं परिकल्पयामि स्वाहा इं वायुत्पात्मने धूपं परिकल्पयामि स्वाहा तं तेजत्पात्मने दीपं परिकल्पयामि स्वाहा स्वम् अमृतत्वात्मने अमृतोपहार नैवेद्यं समर्पयामि स्वाहा संशक्त्यात्मने मनसा ताम्बूल सर्वोपचारपूजां समर्पयामि स्वाहा गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः शृण्वन्नोतिभिः स्वाहा श्रीमहागणाधिपते नमः प्रणो देवी सरस्वती वाजे वाजिनीते धीनाम विप्रियो स्वाहा आनो दिवो बृहतः पर्वतादा सरस्वती जितागन्तु यज्ञं हवन् देवी दुर्शाना घृतादि षड्मान्नो वाचमृतते शृणोतु स्वाहा श्रीमहासरस्वत्या इदं नमः अग्निं दोतं प्रणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुः स्वाहा विश्वानराय विद्महे लालीलाय धीमहि तन्नो प्रचोदयात् स्वाहा भूर्भुवस्सुवः ॐ ब्रह्म अग्नये स्वाहा अग्नये तन्नमः गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः ॐ ह्रीं नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा स्वाहा सदसस्पतिमद्भुतं प्रियनिर्यस्तकाम्यं सनिं मेधामयासु शक्तिस्वाहा श्रीमेधा दक्षिणामूर्तिदेवताय तन्नमः ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे ॐ श्रीं ह्रीं हयग्रीवाय स्वाहा हयग्रीवाय नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानि स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानि स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानि स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानि स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानि स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानि स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानि स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद
सर्वजनं मे वसुमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसुमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसुमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसुमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसुमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसुमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसुमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसुमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसुमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसुमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसुमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसुमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसुमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसुमानय स्वाहा स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा नमो पुरातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने सरस्वताय श्रीवरदमूर्तये नमो नमः स्वाहा श्रीमहागणाधिपतये लक्ष्मीगणपतये नमो गांभुतये नमः संजीवते त्वं ह्रीं समर्भवद्धूरावनिजुगुताध्यानम् बीजानोरगदेक्षुकारं कुलचक्राब्जपाशोत्पलं निषेद्यस्य विषामत्नकलशप्रत्यन्तरं भूर्हा तेजो वल्लभया सपद्मकरया सृष्टोत्पलद्धूर्या विष्णोत्पत्तिपतिर्होत्पतिपतिर्होत्पतिर्पात्रेषु गन्धं वर्गिप्यान् स्वां आकाशपात्रे पुष्पं वर्गिप्यान् स्वाहा वायुपात्रे धूपं वर्गिप्यान् स्वाहा पात्रे दीपं वर्गिप्यान् स्वाहा अमृतपात्रं नवहार नैवेद्यं समर्पयामि स्वाहा विद्यात्मनः ताम्बूलान् सर्वोपचारपूजां समर्पयामि स्वाहा अनेन याज्ञे श्री लक्ष्मी रुद्रदेवता मूल मंत्र जपो होमेन भगवान सर्वात्मना श्री परमेश्वर श्री राजे फलम श्री परमेश्वरार्पणमस्तु अस्य श्री तारा महामन्त्रस्य अक्षोभ्यर्षिः भवति छन्दः श्री तारा देवता हरिं बीजं हुं शक्तिः फट् कीलकं श्री तारा परमेश्वरी देवता सम्पूर्ण कृपा कटाक्षफलमित्यर्थे हवने विनियोगः ओं ह्रां दुष्टाभ्यनमं ह्रीं तर्जनीभ्यनमं ह्रूं मध्यमाभ्यनमं हरीं नाभ्याभ्यनमं हरं दृष्टाभ्यनमं हरा कपटकृष्टाभ्यनमं हरा त्रां हां एकजटाय हृदयाय नमः ह्रीं क्रीं ह्रीं तारुण्ये चतुर्भुजे स्वाहा ॐ ह्रूं त्रूं हूं वज्रोदकाय शिखाय ॐ हरैं क्लीं हैं उग्रताराय कवचाय ॐ हरौं त्रौं हौं महापरिवाराय नेत्रत्रयाय ॐ हरः हरः हः पिङ्गोग्रैकजटाय अस्त्राय भटु भूर्भुवस्वरगन्धः ध्यानम् पिङ्गोग्रैकजटां लसत्सुरसनां दंष्ट्राकराळां नकराळान्नां चर्मद्वैपि वरङ्कटौ विदधतीं श्वेतास्थिपट्टालिकाम् अक्षोभ्येन विराजमानशिरसं स्मेराननां भौरुहां तारां शावभुतानुनां दृढभुजामम्बां त्रिनेत्रां भजे फलं प्रसिद्धात्मकायै श्री तारा परमेश्वरी नमः
गंधं प्रकल्पयामि स्वाहा आकाशत्वात्मिकायै पुष्पं प्रकल्पयामि स्वाहा वायुत्वात्मिकायै धूपं प्रकल्पयामि स्वाहा अमृतत्वात्मिक अमृतोपहार नैवेद्यं समर्पयामि स्वाहा शक्त्यात्मिकाय मनसा ताम्बूलान् सर्वोपचारपूजां समर्पयामि स्वाहा गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ओम भूर्भुवः स्वाहा ओम ह्रीं श्रीं हुं फट् तारादेव्यै नमः स्वाहा ओम ह्रीं श्रीं हुं फट् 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 स्वाहा ओम ह्रीं
स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं हुं फट् स्वाहा ॐ ह्रीं स्त्रीं
हुं फट् स्वाहा ॐ ह्रीं श्रीं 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 हुं फट् स्वाहा ॐ ह्रीं ह्रीं ॐ ह्रीं श्रीं हुं फट् स्वाहा ॐ
हरां त्रां हां देवतायै हृदयाय नमः ओम ह्रीं क्लीं ह्रीं तारिणी कृते स्वाहा ओम हुरुं त्रू भूः वज्रोदकाय शिखाय वृषो ओम हरैं त्रैं हैं उग्रताराय कवचाय ओम हरौ त्रौ हौ महापरिवाराय नेत्रत्रयाय वृषो ओम ह्राः ह्रः हहः पिंगो गैकटकाय अस्त्राय भटो स्वभोर्भुवादि विमुखाध्यानम् पिंगोग्रैकजटां लसत्सुरसनां दंष्ट्राकराळाननां कर्मद्वैपिवरङ्कटौ विदधतीं श्वेतास्त्रिपट्टालिकाम् अक्षोभ्येन विराजमानशिरसं स्मेरान्नां भूर्हां तारां सावहृदासनां दृढकुटाम् अम्बां नेत्रां भजे श्रीत्वात्मय श्रीतारापर्यन्तायै नमः ब्रह्मं प्रकृत्यां स्वाहा अम्माकाशत्वात्मकाय पुष्पं प्रकृत्यां स्वाहा वायुत्वात्मकाय ध्रुवं प्रकृत्यां स्वाहा त्वं तैलत्वात्मकाय दीपं प्रकृत्यां स्वाहा त्वम् अमृतत्वात्मका अमृतोपहार नैवेद्यं समर्पयामि स्वाहा संशक्त्यात्मकाय मनसा ताम्बूलात् सर्वोपचारपूजां समर्पयामि स्वाहा गृह्यादिवत्ते संग्रहाणात्मकं जपं सिद्धिर्भवत्मे श्री अनेन व्याकृतभाषाभगवते भगवते महामंत्र जप अवनेन भगवान सर्वात्मकः श्री परमेश्वर सुप्रीम श्री तारा भगवती देवता दुर्गा परमेश्वर देवता श्री परमेश्वरार्पणमस्तु अन्तेन उपस्थाः अनुमतेन उपस्थाः सरस्वतेन उपस्थाः देवतविदः प्रासावीः Hari Om. Respected viewers, now completed Lakshmi Ganapati Tara Yajnas. We take small break. 5 minutes after we continue the Samahavidya Yajna. Next we doing Chandi Yajna. Thank you for watching. Hari Om. Now we doing Chandi Yajna. Please watch and enjoy. Hari Om. Sri Matre Namaha. ओम नमस्ते श्री प्रथम मध्यमात्र चंडी सतोहिते प्रथम मध्यमात्र राणां ब्रह्मविष्णुराजया गायत्री कृष्ण दिवस नाम श्री महाकाली महालक्ष्मी महासरस्वती देवता नंदा जागृति महाशक्त्या नंदिका अर्कलदिगा दुर्गा भ्रामर योगी जानकी यात्रा गीत सामवेदा ध्यानानि श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी श्री दुर्गा चंडी परमेश्वरी देवता संपूर्ण कृपा कटाक्षे हवने योगां खट्टी निशुल निर्भरागति यखनी था शंखिनी जावनिवार भृंडी प्रज्ञा भाम पुष्टाम ध्यान महा शूले पाय नोदे पाय खड्गेनि जाम के घंटा स्वरण नपाय तम ध्यान सुने जातनि ध्यान महा प्राच्याम लक्ष प्रति ध्यान नि जरक दक्षिणे ब्राह्मण हेना पुरुष से उत्तर शांतय श्री मध्यम ध्यान महा सौम्यानि अनुमानि त्रैलोक्य विदर्भे अनजात्यत घोरान तीर्थास माता भवना का ध्यान महा खड्गेनि दादिनि शास्त्राणि के कार पल्लव संगीत एकस्मान् रक्ष सर्वतः कनिष्ठिका ध्यान महा सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भे भ्यस्त्राहिनोदे विद्ये देवमोत्सवे कर्तव्यमुष्ठा ध्यानमः खड्गिनी चूर्णी घोरा गर्दिनी चक्रणी था शंखिनी जापनिमान भिन्दी बलिघाय भाहति आय महा शूलेन पाहिनोदे पाहि खड्गेन जाम के घंटा स्वरेण नपाय चाम ज्ञानस्नेन दैवते स्वाहा प्राच्याम रक्ष प्रतीच्यान जिल्लिके रक्षदक्षिणे भावनेन अतुलुना प्रसादे सुखायुत सौम्यानि अनुरूपाणि त्रैलोक्ये विदर्भे अनजात्यत घोरान रक्षा स्वास्ता भवतां खड्गचूर्णानि शास्त्राणि दिगे कारा पल्लव संगीत एकस्मान् रक्ष सर्वतः नेत्रत्रय तो सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भेयभ्यस्त्राय नोदे विद्ये देवमोत्सवे अस्त्राय भटुर्भूतभूतः ध्यानम् विद्युद्दामो प्रभावं प्रकटति स्कन्धतरा भीष्मा कन्याभिः करवालखेटवरसिद्धस्ता व्यासे तां स्तैष्टकृगदासखेटविशुकां चापं मुण्डद्वनीं भाणां लानां शशिधरां दुर्गां नेत्रां भजे लम पृथ्वी स्वात्मनाय श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी श्री दुर्गा चंडी परमेश्वरी देवताय महागंधं प्रकृत्यां स्वाहा महाकात्वात्मकाय पुष्पं प्रकृत्यां स्वाहा वायुस्वात्मकाय ध्रुवं प्रकृत्यां स्वाहा त्रं तैलस्वात्मकाय दीपं प्रकृत्यां स्वाहा अमृतस्वात्मकाय अमृतोपहार नैवेद्यं स्वाहा संशक्त्यात्मकाय मनसा ताम्बूला सर्वोपचारपूजां समर्पयामि स्वाहा गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म श्री गुरवे नमः ओम नमश्चंडिकाय ओम ऐं मार्कण्डेय उवाच स्वाहा सावर्णसूर्यतनयो योमनुत्कथ्यते नमः निशामयदुत्पत्तिं विस्तरा भूतं स्वाहा महामाया विभावेन यथा मन्वन्तराधिपः सबभुव महाभाग सावर्णस्तनयोरवे स्वाहा स्वारो दिशेन्तरे पूर्वं चैत्रवंशोद्भवः सर्वसवनाम राजा भूत समस्ते श्रीमण्डले स्वाहा तस्य पालयित सम्यक् प्रजाः पुत्राणि पौरुषां बभूवुषत बभूवाः कोलाविध्वंसिनः तदा स्वाहा तस्य तैरभवद्युद्धमति प्रबलदण्डिनः न्यूनैरपि सुते युद्धे कोलाविध्वंसभिर्जितः स्वाहा
ततस्वमाया तो निजदेशाधिपो भवतो आक्रान्तस्य महाभागस्तैस्तदा प्रबलाभिस्वाहा अमात्यैर्बलिभिर्दुष्टैर्दुर्बलशिबिरात्मभिः कोशबलञ्चापहृतन्त्रापि स्वबलेर्स्वाहा ततो मृगयां व्याजेन हृतस्वाम्यस्य भूपतिः एकाकी हैमानस्य विकामगहनं वनं स्वाहा ततप्राश्रममुद्राक्षी द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णमुनिशिष्योपशोभितं स्वाहा तस्थौ कञ्चित् सकालं च मुनिना तेन तत्कृतः इतश्चेतश्चैतनमुस्तस्मिन् मुनिवराश्रमे स्वाहा स्वचिन्तयत् तथा तत्तनुमत्वा कृष्णचेतनः मत्पूर्वैस्पादितं पूर्वं मया हीनं पुरं हि तत्स्वाहा मद्धृत्यैस्तैरसद्धृत्यैर्धर्मतः वा न जाने सप्रधानो मे शूरो हस्ते सदा मधुस्वाहा मम वैदिवशय्यातः कान्भोगानुपलप्स्यते येन मानवता नित्यं प्रसादधनभोजनैः स्वाहा अनुवृत्तिं ध्रुवन्तेऽद्य कुर्वन्ति निर्मीभृताम् असम्यग्वे शैलैस्तैः कुर्वद्भिः सततं यं स्वाहा सञ्चितस्वदुःखेन क्षयं कुशोदमिष्यते एतच्चान्यच्च सततं चिन्तयामास पार्थिव स्वाहा तत्त्वविप्राश्रमाभ्यास वैश्यमेकं ददर्शसः सपृष्टस्तेन कस्तं भो हेतुश्चागमने तगस्वाहा स्वशोकयो तस्मात् दुर्मना इव लक्ष्यसे इत्याकर्ण्यवचो देव्यास्तूतः इत्याकर्ण्यवचस्तस्य भूपतेः प्रनियोजितं स्वाहा प्रत्युवाच तं वैश्यः प्रश्रयामृतं स्वाहा वैश्य उवाच स्वाहा समाधिर्नां वैश्यहं त्वन्नोधिर्नां ये स्वाहा पुत्रधारेन्द्रस्तचरणलोभागसाधुभिः गृहेणश्च धनेर्दारैः पुत्रेणादाय मे धनं स्वाहा वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहन्नवेद्यपुत्राणां कुशलाकुशलात्मिकां स्वाहा प्रवृत्तिं स्वजनानां च दाराणां चातसंस्थितः किन्तु तेषां गृहे क्षेममुख्यं किन्तु तां कृतं स्वाहा कथं ते किन्तु तद्दुत्तां दुदुत्साः किन्तु मे स्वाहा राजोवाच स्वाहा यैर्निरस्तो भवान् लुब्धैः पुत्रदाराधिभिर्धनैः स्वाहा तेषु किं भवतु स्नेहमनुबद्धानिमानसं स्वाहा वैश्य उवाच स्वाहा एवमेतद्यथा प्राह भवान् स्वद्गतं च स्वाहा किं करोमि न बध्नाति मम निष्ठिरतां मनः यैः सन्त्यज्यपि दुस्नेहं धनलुब्धेर्निराकृतः स्वाहा पतिस्वजनहार्दं च हार्दिते श्वेवमेव नः किमेतन्नाभिजानामि जानन्नपि महामते स्वाहा यत्प्रेमप्रवणञ्चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्सिञ्जते स्वाहा करोमि कियन्नमनस्तेष्वप्रीतिशुनिक्षरं स्वाहा मार्कण्डेय उवाच स्वाहा ततस्तौ सहितौ विप्रतं मुनिं संवत्सितौ स्वाहा समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा ततौ यथान्यायं यथार्हं तेन संविदं स्वाहा उपविष्टो कथाः काश्चिच्चक्रतुः वैश्यपार्थिवौ स्वाहा राजोवाच स्वाहा भगवं स्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत्स्वाहा दुःखाय मे मनसः स्वस्तिता यततां विना मम त्वङ्गतराज्यस्य राज्याङ्गेष्वखिलेष्व विस्वाहा जानतोऽपि यथाज्ञस्य किमेतन्निसत्तमा अयञ्जलि कृतः पुत्रैर्दारैर्भृत्यैस्तथोक्षितस्वाहा स्वजनेन च सन्तक्तस्तेषु हार्दे तथाप्यते एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ स्वाहा दृष्टदोषे विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभागेन्मोहो जान्योर्पि स्वाहा ममास्य च भवत्येष विवेकान्धस्य मूढता स्वाहा ऋषिरुवाच स्वाहा ज्ञानमस्तमस्तस्यन्तोर्विषयोचरे स्वाहा विषयश्च महाभागयान्ति एवं पृथक् पृथक् दिवाधाः प्राणिनः केचिद्रात्राबन्धाः तथा परे स्वाहा केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मृगाः सत्यं किन्तु ते नहि केवलं स्वाहा यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं जतं मनुष्याणां यत्तेषां भगवद्गुणां स्वाहा मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयोः ज्ञाने विशुद्धवशीनां पतङ्गान् छावदन्ति स्वाहा कणमोक्षादतान् मोहात् पीड्यमानानपि कृधा मांसामृगव्याघ्रताभिलाषास्तां कृति स्वाहा लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममतावत्ते मोहगत्ते निबन्धः स्वाहा महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्रे श्रियःकार्यो योगनिद्रा जगत्पते स्वाहा महामाया हरेष्टैषातया सम्मोर्तिते जगतो ज्ञानिनां चेतां देवी भगवती सा स्वाहा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विष्णुं जगते चराचरं स्वाहा सैषा प्रसन्नावतारणां भूतबुद्धे सा विद्यापरमामुक्तेर्हेतुभूतातनाथनी स्वाहा संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी स्वाहा राजोवाच स्वाहा भगवन् काहि सा देवी महामायेत्यां भवान् स्वाहा ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विजा यत्प्रभावात् सा देवी यत्स्वरूपा यदुद्भवा स्वाहा तत्सर्वं श्रोतुमिच्छामि तत्त्वं ब्रह्मविदां वरस्वाहा ऋषिरुवाच स्वाहा नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं तं स्वाहा तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मा देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा स्वाहा उत्पन्नेति तालुक्य सानित्याप्यभिधीयते
योगनिद्राय दाविष्टुर्जगत्ये कारणवीकृते स्वाहा आस्ति विशेषमभजत्कल्पान्ते भगवान् प्रभुः तदा द्वावसरोघोरविख्यातो मधुकैटभू स्वाहा विष्णुकर्णमलोद्भूतो हन्तुं ब्रह्माणं विदितो सनाभिगमले विष्णोऽर्चितो ब्रह्मा प्रजापति स्वाहा दृष्ट्वा तावसरोचो गुरोपुसुप्तञ्चिकनार्दनं तुष्टावयोगनिद्रान्तामेकाग्रहृदये स्थितः स्वाहा विबोधनार्थाय हरेर्हन्येत्रगतालयां विश्वेश्वरीं जगद्धात्रीं चिदसंहारकारिणीं स्वाहा निद्रां भगवतीं विष्णोर्तलां चेतसत्प्रभु स्वाहा ब्रह्मोवाच स्वाहा त्वं स्वाहा त्वं सुधा त्वं हिमषट्कारस्वरात्मिका स्वाहा सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका सुधा अर्धमात्रा नित्याजान्त्याविशेषतः स्वाहा त्वमेव सन्ध्या सावित्री त्वं देव जननीपरा त्वयि तद्धारिते विष्णुं त्वयि तत्सञ्चिते देवि स्वाहा त्वयि तत्पालिते देव त्वमत्स्यन्ते सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपादिपारणे स्वाहा तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति स्वाहा महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वञ्च सर्वस्य गुणत्रयीभाविनी स्वाहा कालरात्रिर्महारात्रिर्मोहरात्रिष्टदारुणा त्वं श्री त्वमीश्वरी त्वं हरे त्वं बुद्धिर्बोधलक्षणा स्वाहा लज्जापुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिनिर्गा खड्गनिर्निघोरागन्निजकृणी तथा स्वाहा शङ्खिनीजा प्रीमाणभृतिनिबन्धायुधा सौम्या सौम्यतराजय सौम्येभ्यस्तु सुन्दरी स्वाहा परापराणां परमात्मे परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके स्वाहा तस्य सर्वस्य या शक्तिः सात्वं किं स्तुतिसेदा या त्वया जगत्सृष्टा जगत्पात्यप्रियो जगत्स्वाहा सोपनिद्रावसन्नितः स्तोतिमहेश्वरः विष्णुशरीरग्रहणमहमीशान एव स्वाहा कालिदास्ते तोतस्वां तस्तोतुं शक्तिमान् भवेत् सात्वमित्थं प्रभावैः सूर्यदारैर्देशं सदा स्वाहा मोहयेतो दुराधर्षावसरो मधुकैटभौ प्रबोधन्ति जगत्स्वामी नियतामुच्युतो लघुस्वाहा बोधश्चक्रीतामस्य हन्तुमेतो महासौ स्वाहा ऋषिर्वाच स्वाहा एवं सदा तदा देवी तामसै तत्र वेधवा स्वाहा विष्णोः प्रबोधनार्थाय हन्तुं मधुकैटभौ नेत्रासिनासिका बाहु हृदयेभ्यस्तथोर्थ स्वाहा निर्गम्यदर्शनेतस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दन स्वाहा एकार्णवे चैनात्ततस्तदृशे ततौ मधुकैटभौ दुरात्मानवति विपराक्रमौ स्वाहा क्रोधरक्ते क्षरावतुं ब्रह्माण्डजितोद्यमौ समुत्थाय तदस्ताभ्यां युधे भगवान् हरिस्वाहा पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यति बलोन्मत्तो महामायाविमोहितो स्वाहा उक्तवन्तौ वरोस्मत्तो वृतामिति केशवं स्वाहा श्रीभगवानुवाच स्वाहा भवेतावद्य मे दुष्टो मम बध्यावधामपि स्वाहा किमन्येन व्रेणात्रयतावध्ये व्रतं मम स्वाहा ऋषिर्वाच स्वाहा वञ्चिताभ्यामिति सर्वमापो मे जगत्स्वाहा विलोकिताभ्यां गदितो भगवान् कमलेक्षणः आवाञ्जयनेत्रोर्विसर्गेण परिकृता स्वाहा ऋषिर्वाच स्वाहा तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसीतयोः स्वाहा एवमेषा उत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयिष्णुदामि ते ऐं ॐ नमः स्वाहा जगदम्बार्पणमस्तु ॐ नमश्चण्डिकायै ॐ ह्रीं ऋषिर्वाच स्वाहा देवासर्वभूद्युद्धं पूर्णमब्धशतं पुरा महिषेतुराणामधिपे देवानां च पुरन्तरे स्वाहा तत्रासुरे महावीर्ये देवसैन्यं राजितं जित्वार्चकरान् देवानिन्द्रो भून्महिषासुरः स्वाहा ततः पराजिता देवाः तद्वयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्रेत्रेश गरुडध्वजौ स्वाहा यथा उत्तन्तयोस्तन्तं महिषासुरदेशितं तृतशाः कथयामासुर्देवाभिभव्यस्तरं स्वाहा सूर्येन्द्राग्नियनिरेन्दुना यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वाहा स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि वितरन्ति यथा नृत्यमहिषेन्द्रात्मना स्वाहा एतद्वः कथितं सर्वममरारिविचेष्टितं शरणं वः प्रपन्ना स्म वधस्तस्य विचिन्तितां स्वाहा इत्थं दिशं च देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च मधुकुटीकुटिलान्नहुः स्वाहा ततोऽतिकोपपूर्णस्य चिकृणमदनात्मः निश्चक्रामहत्यजो ब्रह्मणः शङ्करस्य स्वाहा अन्येषां देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्यजस्तच्चैक्यं समगच्छति स्वाहा अतीव तेन सत्कूटं ज्वलन्तमेव पर्वतं ददृशस्ते सुरास्तत्र ज्वालां व्याप्तदिगन्तरं स्वाहा अतुलं तत्र तत्तेज सर्वदेव शरीरजम् एकस्थन्दत भूम्नारी व्याकुलत्रयं दिशा स्वाहा यदभूच्छां भवन्तेजस्तेन जायतं मुखं याम्येन च भवन्तेषा बाहवो विष्णुतेजसा स्वाहा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण च भवतो वारुणेन च जङ्घोरुणितं वस्तेजसा भूस्वाहा ब्रह्मणस्तेजसा पादोदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कुबेरेण च नासिका स्वाहा
तस्यास्तुदन्ता सम्भूता प्रजापत्येन सा नयनत्रत इन्द्रिय तथा पावनते सा स्वाहा भ्रुवौ च सन्धियोस्ते च श्रवणामनुलसिता अन्येषां च देवानां सम्भवस्ते तथां शिवा स्वाहा ततः समस्तदेवानां तेजो राजमुद्भवां तां विलोक्यमुदं परापुरमरामहिषादिता स्वाहा शूलं शूलाद्विनिष्कृष्यतो तस्येपिना कथको चक्रं कृतवान् कृष्णसमुत्पाद्य सुचक्रस्वाहा शङ्खं चौर्णशक्तिन्द्रो तस्य हुताशनः मारुतोदत्तवांश्चापं बाणपूर्णे तथैषधि स्वाहा वज्रमिन्द्रसमुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षं घण्टामयावताद्विजात् स्वाहा कालकण्डाद्विमोदन्नपादिकां प्रजापतिष्ठाक्षमालान्दौ ब्रह्माकमण्डलं स्वाहा समस्तमो भूतेश्वरश्रीदिवाकरः कालश्चतुर्वान् खड्गं तस्याश्चर्मदिनं वरं स्वाहा क्षीरोदश्चमुन्भारमदिरथाम्बरे चूडामणिस्थादिव्यं कुण्डले कनकान् स्वाहा अर्धचन्द्रं खागद्धरं केन्द्रिनां सर्ववारुषो नूपुरोगमवतद्ग्रीवेकं त्वं स्वाहा अङ्गुलीकरत्नानि समस्ता स्वङ्गुलीश्च विश्वकर्मा गौतस्य परसञ्जातं वरं स्वाहा अस्त्राण्यने रूपाणि यथा भेदं अम्लानपङ्कजामालां शरस्यरसिजाभां स्वाहा अद्दद्दलधिस्तस्य पङ्कजञ्जाशोभनं हिमवान् वाहनं सिंहं रत्नानिधानं स्वाहा तदा वशून्यं सूर्यापानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिभूषितं स्वाहा नागहारं तु दौतस्य धत्ते यः पृथिवीमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा स्वाहा सम्मानिता नादोच्चैः साकः सम्भुर्भुः तस्या नादेन घोरेण कर्षणमाभूतं स्वाहा अमाहिता च महता प्रतिशब्दो महानुभूत चक्षुभुस्सकलालोका समुद्राश्चिदकं चिरे स्वाहा चचारवसुधा च सकलाश्च धीधराः जलीयदेवाश्चमुदातामुदुसिंहवाहिनीं स्वाहा तुष्टुगुरूणि यश्चैनां भक्तिनं प्राप्तमूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरालय स्वाहा सन्नद्धाखिलसैन्यात्य समुत्तस्तुदानिधाः आः किमेति क्रोधादाभाषमहिषादः स्वाहा अभ्यधावतं शुक्तमशेषैर्सुरेवृतः सददर्शतो देवीं व्याप्तलोकत्रयान् विशास्वहा पादाक्रान्त्यानतभुङ्किरीटोल्लिताम्बुरां शोभिताशकपाटालां धनुर्ज्यादि स्वनेन तां स्वाहा दिशो भुजसहस्रेण समन्तात् व्याप्य संस्थितां ततः पर्वतैर्धन्तया देव्या सर्वद्विषां स्वाहा शस्त्रास्त्रैर्बोधावत्ते राजीविद्रिकन्तरं महिषासुरसेनानीश्चित्तिराक्षो महासुरस्वाहा विविधे च पश्चान्ये चित्रङ्गबलान्तः कथानामैते षड्विदग्राक्षो महासुरस्वाहा अयुध्यतायितानां सहस्रेण महाहनुः पंचाशद्भिः च निजरसुलो महासुरस्वाहा अयुतानां शतैश्वर्भिर्बाष्पलो युधेरणे यजवादिसहस्रो जरणैकैः परिवारितस्वाहा मृतोरथानां कोट्यातीर्थे तस्मिन् नियुध्यता विडालाख्योयुतानां च पञ्चाशद्भिरथायुधैः स्वाहा युधैः सञ्चेतरथानां परिवारितः अन्ये तत्र युधरथनागहैरुता स्वाहा युधसंज्ञे देव्यासः तत्र महासुराः कोटिकोटिसहस्रैस्तरथानां दन्तिनां स्वाहा अजानां च उत्तरो युद्धे तथा भूमहिषासुरः तोमरैर्भिन्दिपालैः शक्तिभिर्मुसलैः तथा स्वाहा विविधस्वैः देव्या खड्गैः परशुपट्टिजैः केचित् चक्षुपुष्यक्तैः केचित् पाशां तथा परे स्वाहा देवी खड्गप्रहारे त्यजतां हन्तुं प्रतिक्रमः सापि देवी दस्तानि शस्त्राण्यस्त्राणि चण्डिका स्वाहा लीलयैव प्रतिच्छेदनशस्त्रास्त्रवर्षिणी अनायिस्तान्नादेवी स्तूयमानासुरर्षभिः स्वाहा उमोचातपदेः शस्त्राण्यस्त्राणि देश्वरी सोऽपि क्रुद्धो धतसटो देव्या वाहरकेसरी स्वाहा चचारासुरसैन्यशोने श्वेहदाशनः विश्वासानुजयां युध्यमानारणेऽम्बिका स्वाहा त एव सत्यसम्भूता गणाः शतधात्रतः युधुष्टे परशुभिर्भिन्दिपालास्फटिशैः स्वाहा नाशयन्तो सुरगणां देवी शक्तिकुम्भिताः अवादेन पठान् गणाः शङ्खां स्थापरे स्वाहा मृदङ्गां दैवान् विनस्मिन्नित्यमहोत्सवे ततो देवी श्रीशूलेन कथया शक्तिवृष्टिभिः स्वाहा खड्गादिभिर्चित्रधारमहासुरान् पातयामास दैवन्यान् घण्टा स्वनिमोहितान् स्वाहा असुरान् भूयवाचन् वध्वाचान्यानकर्षयितो केचिद्विधा कृतास्ते खड्गपातैस्तथा परे स्वाहा विपोथितानि पातेन कथया भुविशेरते वेमुश्च केचिद्दुर्धिरं मुसलेन भृशं हता स्वाहा केचिन्निमित्ता भूमो भिन्नाश्रीलेन वक्षसे निरन्तरा सर्वभेन कृताः केचिद्रणाधिधे स्वाहा श्रियेनानुकारेण प्राणान्मुद्रस्तदृशान्तनाः केषां जिह्वावच्छिन्नाश्छिन्नग्रीवाः तथा परे स्वाहा श्रीराम सुपेतरण्ये सामन्ये मध्ये विदग्धाः विच्छिन्नरङ्घास्तपरे पेतरुभ्यां महासुराः स्वाहा एकबाह्वक्षिधरणाः केचिद्देव्या द्विधाक्ताः छिन्नेऽपि चान्ये शरसि बलिताः पुनरुत्थिताः स्वाहा कबन्धायुधदेव्याघ्नेतपरमायुधाः नन्दुदुष्टा परे तत्र युद्धेतुर्युलयाश्रिताः स्वाहा कबन्धाश्चन्नशरसः खड्गशक्तिवृष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः स्वाहा पादतीरथनागाश्वैरसुरैष्टवसुन्धरा अगम्यासा भवत्तत्र यत्राभूत् समाहरणः स्वाहा
शोणितौघा महानद्य सद्यस्तत्र प्रसुश्रुः मध्ये जातकसैन्यस्य वारणासुरवाजनां स्वाहा क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्द्ये कै यथा वह्निस्तन्नदारुमहादेव स्वाहा स च सिंहो महानादमुत्तुरन्धुतकेतुरः शरीरेभ्यो मरालीनामसूनि विविन्दति स्वाहा देव्या गणेशदैस्तत्र कृतयुद्धं महाश्रैः यथैषां स्तुतशुद्धदेवाः पुष्पपुष्टिं विश्वाहा जगदम्बार्पणमस्तु ओं नमश्चण्डिकायै ओं हरीं पृशुर्वाच स्वाहा निहन्यमानं तत्सैन्यमलोक्तु महासुरः सेनानीश्चिक्षुरः कोपाद्यो योद्धुमथाम्बिकां स्वाहा सदेवीं शरवर्षेण ववर्षसमरेतुरः यथा मेरुग्रेश्वन्यन्तोयि वर्षेण तयिदस्वाहा तस्य चित्वाद्यो देवी लीलयवशरोद्गरान् जघानतुर्गान् बाणान् तस्य चित्वाद्यो देवी लीलयवशरोद्गरान् जघानतुर्गान् बाणैर्यन्तारं जीवोजनां स्वाहा चिच्छेदच धनुस्सद्योध्वजं च समुच्छ्रितं विव्याधदेव गात्रे छन्नधन्वानमाशुगे स्वाहा सच्छिन्नधन्वा वरथो हताशो हततार्थे अभ्यधावतां देवी खड्गकर्मधरो स्वाहा सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघानभुजसव्यदेवी मुख्यतिवेगवान् स्वाहा तस्याः खड्गो भुजं प्राप्य पफालं प्रपतन्दना ततो जग्राशूलं सकोपाधर्मलोचन स्वाहा चिक्षेपच ततस्तत्त्व भद्रकाल्या महातरः जाज्वल्यमानं तेजोभिरभिबिम्बविमां स्वाहा दृष्ट्वाग्रापतच्छूलं देवी चूलमुञ्जता तच्छूलं श्रद्धातेर्नीतं सचमहासुरस्वाहा हते तस्मिन् महावीर्यमीशसिजमुद्भुतौ आदिकामकजारूढश्चामरस्तरशार्दनस्वाहा सोऽभिशक्तिं ममाचाच देव्या तां मुक्तादुर्गम् ओङ्काराभ्यतां धूमोपातयामसरस्तुधां स्वाहा भग्नां शक्तिनिवृत्तां दृष्ट्वा क्रोधसमुद्भः शिक्षेपजां रश्वलं बाणे स्फुटरसाच्छिनः स्वाहा ततः सिंहसमुत्पत्तिगजकुम्भान्तरे स्थितः बाहुरुध्ये निधेतेनो चैस्तुतशारिणः स्वाहा इच्छमानौ तपस्तौ दुष्मान्नागान्मही गतौ युधाते समृद्धौ प्रहारैरत्दारुणैः स्वाहा ततो वेगात् समुत्पत्य निपत्य जनकारिणां करप्रहारेण शिरश्चामरस्य पृथक् कृतं स्वाहा उदग्रश्च रमे देव्याशलावृक्षादिभिर्हतः दन्तपुष्टितलैश्च विकरालश्च निपातितः स्वाहा देवी क्रुद्धा गदापातैश्चूर्णयामासदोद्धतं वाष्टलं भिन्दिपालेन बाणैस्ताम्रं तथान्धकं स्वाहा उग्रासिमुग्रवीर्यं तथैव च माहं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी स्वाहा बिडालस्यासनकायात् पातयामासवै शिरः गन्धरन्तर्मुखञ्चो भवशरेर्नियमक्षं स्वाहा एवं सञ्चयमानितु स्वसैन्यमहिषातुरः माहिषेण स्वरूपेण त्रासयामास्तार्गणां स्वाहा कांचित्तुण्डप्रहारेण खरक्षेपैः तथा पुरान् लाङ्गुलिताड्तांशान्यान् शृङ्गाभ्यां च विदार्तान् स्वाहा वेगेन कांशितपुरान्नादेर्भ्रमणेन च विश्वासभवनेनान्यान् पातयामासभूतले स्वाहा निपात्य प्रमथानीकमभ्यधावत्सोतुरः सिंहं हन्तुं महादेव्याः कोपञ्चक्रेतोऽम्बिका स्वाहा सोऽपि गोपान् महावीर्यः प्रक्षण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्चांश्चिक्षे पचननादितः स्वाहा वेगभ्रमणविक्षुण्णमहीतस्य विशीर्यता लाङ्गूलेन हतश्चाब्धिः क्लावयामासतः स्वाहा धृतशृङ्गविभिन्नाश्च खण्डखण्डैर्घनाः श्वासादिनास्ताश्रसोनिपेतुं नभसो जला स्वाहा इति क्रोधसमाधमागमापदन्तं महासुरं दृष्ट्वा सा चण्डिकाकोपं तद्वद्धारिताकरोत् स्वाहा साक्षित्वातत्वेवान् तन्मुन्धमहासुरं तत्याजमायुषमुरूपं स्वविबद्धो महामुधे स्वाहा ततः सिंहो भवत्सद्यो यावत् तस्याग्निकाचरः छेन्नत्तेतावत् पुरुषखड्गपाणिर्दर्शितः स्वाहा तत एव शुभसुन्देवी चिच्छेदितैः तङ्खड्गचर्मणा सार्धं स्वभून्महागजस्वाहा करेण च महासिंहं तञ्च कर्षजगच्युता कर्षतस्तकरं देवी खड्गेन नृकं स्वाहा ततो महासुरो भूयो माहिषं पुपुराचितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं स्वाहा ततः क्रुद्धा जगन्माता चण्डिकापानं तवं पपौ पुनः पुनश्चैव जहासारुणलोचना स्वाहा ननर्दचातुरस्सोऽपि बलवीर्यमुदोद्धतः विषाणाभ्यां निक्षेपचण्डिकां प्रतिभूधरां स्वाहा सात्तान् परितां स्तेनतो नयन्ति सुरद्गरैः उवाचितं मदोद्धूतमुखरागाकुलाक्षरं स्वाहा देव्युवाच स्वाहा गर्जकर्जक्षणं मूढामुधि यावत्वाभ्यं मया त्वयि त्रे गद्यशन्त्याशुदेवता स्वाहा ऋषुर्वाच स्वाहा एवं मुक्तासमुत्पत्ति सारूढाकं महासुरं पादेनाक्रम्य कण्ठेन शूलेन नैवताडि स्वाहा ततः स्वरूपदाकरान्तया दक्षाततः अर्धनिष्क्रान्त देवासी देव्या विध्येन संहृतः स्वाहा अर्धनिष्क्रान्त देवासु विद्यमानोभान्द्रः तया महात्मादेव्या शिरच्छित्वादिपादितः स्वाहा ततो हाहाकृतं सर्वं दैत्यसैन्यन्नाश्रितो प्रहर्षञ्च परन्दिग्मुष्टकला देवतागणः स्वाहा पुष्टुष्टां सुरादेवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो निवृतश्चाप्सुरगणः स्वाहा
जगदम्बार्पणमस्तु नमश्चण्डिकायै ओम ह्रीं प्रचुर्वाच स्वाहा शक्रादेश्वरगणान्यते दिविर्य तस्मिन् दुरात्मनसरारिबले स्तेव्या तान्तुष्टुवः प्रणति नमशरोधरं स्वाभाग्भिप्राहर्यपुलकोत्तमदेवते हास्वाहा देव्याया तत्रदुर्निदात्मनित्याभिषेकदेवगणस्य समूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्यारसात्मविधानविधानशां स्वाहा यस्याः प्रभावमुद्रं भगवान् तो ब्रह्मा हरश्च नहि वक्तुमनं परश्च साचण्डिकाक्षरजगत्परिपालनाय नाशाय काकोपेश्वरतिं स्वाहा या श्री स्वयं सुकृतिरां भुवनेषु लक्ष्मीः पापात्मनां प्रकृतियां हृदयेषु बुद्धिः श्रद्धा सदां कुलजनप्रभोस्य लज्जातान्तां परिपालयते विश्वं स्वाहा किं वर्णयाम तव रूपमचिन्त्य किञ्चादिवीर्यमसृक्षैकार्यभुगे किञ्चाहवेषु तवाद्भुतानि सर्वेषु देवेषु देवगणादिकेषु स्वाहा हेतुसमस्तजगतां त्रिगुणाभिदोषे विज्ञायते हरिहरादिभ्यव्यवहार सर्वाश्रिया किलवदं जगतं प्रभूतमव्याकृताः परमात्मविस्तमाध्याः स्वाहा यस्याः समस्तदुर्गानुभूतिर्निर्निकृतिं प्रिया सकलेषु मुखेषु देवी स्वाहा सुमे पुत्रगणस्य विदुत्ते दुत्यादिशे तवदेव गणैः स्वाहा यामुद्धे महावताकमभ्येषु देवीले प्रियदत्तुपारैः मोक्षार्थभिर्बुलिभिरस्तमस्तोदे विद्यासा भगवती परमान्ये स्वाहा शब्दात्मिका सेवलग्निशाब्दधार्मिकेधर्म्यपदपाठवदां देवी त्री भगवती भवभावनाय वार्तार्थसर्वजगतां परमार्थहन्त्री स्वाहा मेघासु देवीन्द्राग्रहासु सारा दुर्गा दुर्गभवगाग्नो गंगा श्रीकैटभारहृदयप्राधिवासा गौरीप्रतिष्ठा स्वाहा ईशत्सहासमूलं परिपूर्णचन्द्रबिम्बानुकारी कनकोत्तमताधिकातम् अत्यद्भुतप्रहृतमात्तरुषास्थानवक्त्रकुलं सहसामहिषासुरेण स्वाहा दृष्ट्वा दुर्गैकरालमुद्यच्छशाकदुर्गच्छवियसज्जः प्राणानुमोचमहिषत्तद्दिव्यत्रं कैतीव्यदेः कुचितान्तकदर्शयन् स्वाहा देवी प्रसीद परमा भवति भवानि सद्यो विनाशेषु गोपवती कुलानि विज्ञातमेतदधने वेदस्तमेतन्नितं बलं सूदनुमहिषासुरस्य स्वाहा ते संवता जनपदेषु धनानि तेषां रतसीदबन्धुवर्गः धन्यास्तेवनभृतात्मजभृत्यदारा येषां सदा विदिधा भूति पूर्णा स्वाहा धर्म्याणि देव सकलानि देव कर्माणि नित्यावृतः प्रतिदिनं सकृतीकरोति स्वर्गं प्रयाति ततो भवति प्रसादान्मपत्र्येण फलदानमुदेवितेन स्वाहा दुःखे स्मृता हरतभीतमुषेणस्वत्थये स्मृता प्रतिमतिं शुभान्दासि दारिद्र्ये दुःखभयहारका तदन्यासर्वोपकारकरणाय सदा प्रवृत्ता स्वाहा येभिर्हते दुःखं तथैते कुर्वन्तनामकायकराय पापं सङ्ग्राममुक्तिमधिगम्यतमं प्रियान्तमत्वेतनोर्महितान्विहंसुदेव स्वाहा दृष्ट्वैव किं न भवति प्रकरोति भस्मसर्वासुरानुषे प्रहिणोजस्त्रं लोकान् प्रियान्द्रिपूर्वभिहितत्वभूतायुक्तमतिर्भवते स्वपितेत्साद्भिः स्वाहा खड्गप्रभानिकर्वस्फुरणे तथोग्रैशूलाग्रकान्तिर्वहेन सुराणां खण्डयोग्यानन्तं लोकेतान्ते स्वाहा दुर्वृत्तवृत्तशर्मं तव देवी शीलं रूपं तथैतरुतिङ्गमतुल्यवतीः वीर्यसहस्रहृदयपराक्रमाणां वैदेश्वरप्रकृतिर्दयान्ते संस्वाहा केनोपमा भवतदेशपराक्रमस्य रूपं च शत्रुभैकारितिहारपुत्रा चित्ते कृपा समरनिष्ठुरता तुष्टा त्वय्येव देवहृदयमूलत्वय विस्वाहा त्रैलोक्यमेतदखिलं त्रिपुराशने नेत्रातं त्वया सवनमूर्धन्ये विहत्वा नीतादिवं कृपगणा भैमप्यपास्तमस्माकमन्मद सुराजिभवनमस्ते स्वाहा तुलेरपाहि शक्यर्चामुखे घण्टा स्वरेण पायचापत्यादिस्वेन स्वाहा प्राच्यां वृक्षप्रतीच्यादिशटिके रक्षदक्षिणे भावनेनात्मसुरसुत्तरस्यान्थे स्वाहा सौम्यानि यानि रूपाणि त्रैलोक्ये वितरन्ते यानि चात्यर्थघोराडिते रक्षास्मां धावं स्वाहा खड्गशूलगदादिन्यासास्त्राणि करपल्लवसन्निहितस्मालक्षणं स्वाहा ऋषिर्वाच स्वाहा एवं स्थिता सुरेभिः कुसुमैर्नन्दनोद्भवैः अर्चितादिकतान्धात्रे तथा गन्धानुलेपनैः स्वाहा भक्त्यागमस्तैर्दृशैर्दिव्यैर्धूपैर्धूपिता प्राहप्रसादधूपे समस्तां प्रणतां सुरां स्वाहा देव्युवाच स्वाहा प्रियतां ततः सर्वे स्वत्वभिवाञ्छितं स्वाहा देवाहूतु स्वाहा भगवत्यागमं सर्वं न किञ्चिदवशिष्यते स्वाहा यदयन्यः दशत्रुस्माकं महिषासुरः यदि चापि रोदयस्त्रियास्माकं महेश्वरि स्वाहा संस्कृतात्मनो हिंसेथा परमार्थः यश्च मत्यस्तवेरेभिस्तां स्तोषत्यमनान्यः स्वाहा तस्य वित्तर्थे विभवे धनदारार्थं पदां वर्धयेस्मत्प्रसन्नार्थं भवेथा सर्वदा स्वाहा ऋषिर्वाच स्वाहा इति प्रसादादि व्यक्तिगतोऽर्थयथात्मनः तथेत्युक्ता भद्रकाली बभूवं प्रतितां स्वाहा इत्येतद्गम्भूवसम्भूता सायिथापरा देवी देवशरीरेभ्यो जगत्रैः श्री स्वाहा पुनश्च गौरी देहात् समुद्भूतायथाभूत पथायुक्तरीत्यानां स्थानं भयो स्वाहा रक्षणाय लोकानां देवानां उपकारणे तक्षणश्वमयाख्यानं यथा प्रथयामते हरि ओं नमः स्वाहा जगदम्बार्पणमस्तु ओं नमः श्रीनिकाये ओं क्लीं कुसुमात् स्वाहा
पुराशुम्भरशुम्भाभ्यां सुराभ्यां श्रीपतेः त्रैलोक्येच भागाचरता मदवनाशयात् स्वाहा तावे वसूदितान्तद्वदधिकारं धेनुवम् कौबेरमथे याम्ये चक्राते वरुणस्य स्वाहा तावे ओमवर्धन्ते कृतर्वन्धिकर्मच ततो देवान् युद्धता भ्रष्टराज्याः पराजिताः स्वाहा प्रदाधिकाराः पुरुषास्ताभ्यां सर्वेन्द्राः महासुराभ्यां तान्देवीं संस्मरन्ते पराजिताः स्वाहा तयास्माकं वरोधत्वयथापत्सुताखिलाः भवतां नाभिष्यामि तत्क्षणात् परमात्मस्वाहा इति कृत्वा देवाहनुमन्तर्निकेश्वरं जग्मुस्तत्तत्त्वदेवी विष्णुमायां प्रदुष्टुं स्वाहा देवा स्वाहा नमो देवस्याभ्यजाता श्रीमत्पार्वत्यादेः बन्धिरभिरोगभ्यमखिलो केशवं श्री स्वाहा तेन कृतान्ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्नकृच्यते स्वाहा ऋषुवत् इति चेति च वक्तव्या साकत्वा वचनानुभा यथा चाभ्ये सम्प्रीत्यर्था च मुद्रिया लघुस्वाहा सतत्र गत्वा इत्रार्थे शैलोदेशे दिलोभने सादेवीतां तत्रः श्लक्ष्णं मधुया गिरा स्वाहा दूतोवाच स्वाहा देवी दैत्येश्वर शुंभ त्रैलोक्य परमेश्वरः दूतो हंतैश्वरस्ते पक्षकाग्नः स्वाहा अव्याहताग्नि सर्वसे श्रियंसु निर्पिताखिल दैत्यार्षीदाहृषु स्वाहा मम त्रैलोक्यमखिलं मम देवावदानगः एकभागान् हंसवागः स्वाहा त्रैलोक्यवरुत्तनौ शर्षेतः तथैव त्रैलोक्यवरुत्तनौ शर्षेतः तथैव हत्वा देवेन्द्रवाहं स्वाहा क्षीरोदं समन्वतमस्वपूर्णमावधेः उष्णेश्वरं सविद्यगर्पणिपतितं स्वाहा यानि जान्यान् देवेषु गन्धर्वेषु दिनेर्विचारत्नभूतानि तानि मयि एव शोभने स्वाहा स्त्रीरत्नभूतान् त्वां देवि लोके न्यामहे वयं स्वात्मस्मान् भागक्षेतोरसंयोरिं स्वाहा मां वां वां शुम्भं भजत्तच्चलभागभूतानुवीत स्वाहा परमेश्वर्यमतलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्यात् मालोचमत्परिग्रहणां स्वाहा ऋषुर्वाच स्वाहा इत्युक्तासात् दादेवी गम्भीरां तस्मृता जगो दुर्गा भगवती भद्रायेदं भारतीये स्वाहा देव्युवाच स्वाहा सत्यमुक्तं ध्यानात्मविख्यातं त्रैलोक्यादिषु शुम्भश्चापितादुषस्वाहा किन्त्वत्रयत्वविज्ञातं विख्यातं श्रीजयकथं सुविधामं बुद्धिद्वात् प्रतिज्ञायान्तां पुनः स्वाहा योमाव्यं सङ्ग्रामे योमे तत्त्वं विमोहति योमे प्रतिपलोलोके सुमे भर्ताभिरुष्टि स्वाहा तथा गच्छति शुम्भोदरशुम्भो महातरामान्वित्वाकिं हातुमे लघुस्वाहा दूतौवाच स्वाहा अवलिप्तात् वैवन्तं देवं विवाकृता त्रैलोक्यकः पुमातिष्ठ्यते शुम्भशुम्भयो स्वाहा अन्येषां दैत्यानां सर्वे देवानुवो यदि तिष्ठन्ति सम्मुखे देवी किं पुनः त्वमेकः स्वाहा इन्द्राद्यासकलादेवाः तत्सुदेशानसैक्लेशं भाजीनां कथं तेषां स्त्रीप्रिया मुखं स्वाहा सात्वं गच्छमेवोक्तपाशं तद्भर्षं भयोः एषा कथं युद्धगौरवामागमिष्यति स्वाहा देव्युवाच स्वाहा एवमेतत् भर्षं भजाभिदिवां प्रतिज्ञानयतनालोचिता प्रास्वाहा सत्वं गच्छमेवोक्त तेजे सर्वान्ततः नित्वा सुरेन्द्राय सचयुक्तं करोतु तत् स्वाहा निर्वार्पणमस्तु ओम नमश्चण्डिकायै ओम क्लीं सुदुर्वाच स्वाहा नित्याकर्ण्य वदोदेव्या सुदूतमर्षबुद्धः समाकृष्टसमागम्य दैत्यराजाय पुत्रः स्वाहा तस्य दूतस्य तद्वाक्यमाकर्ण्या दुराणतः प्रधप्रः दैत्यानमधिबन्धोमलोचनं स्वाहा हे धूमलोचनाष्टं सदैन्यपरिवारतः तामानैव बलादुष्टाङ्गशा कर्षुकुलां स्वाहा तत्परित्राणतः कश्चिदितिवत्तिष्ठते प्रहासहस्रव्यमरोऽपेक्षोगन्धर्वयो वा स्वाहा ऋषुर्वाच स्वाहा तेनाभ्यक्तस्य श्रीधरश्रीशोभमलोचनः वरदश्चादात्राणां सुराणां ततयो स्वाहा तदुष्ट्वाता स्वदेवीनाथलं सुरां जगालोच्य प्रियाहिमं प्रियो स्वाहा न चेत् प्रीत्यादि भवति मद्भर्ता रूपैश्रितो बलान्नयामे शकेशा कर्षुकुलां स्वाहा देव्युवाच स्वाहा दैत्येश्वरेण प्रीतो भगवान् बलसंयुतः बलान्नैर्मामेव कृतकृत्ये करोम्यहं स्वाहा ऋषुर्वाच स्वाहा इत्युक्तस्य विधावतामधुरो धौमलोचनः अवतारणे ब्रह्ममताधिकारान्विका स्वाहा अथ क्रुद्धं महादेवमधुराणान्धाभिगा ववर्षदाय ज्येष्ठीग्ने तथा च केवलस्वधे स्वाहा ततो धृतसडक्पवात्रत्वानादनुभैरवम् अपातासवदेनायां सिंहो देव्या स्वाहा स्वाहा कांशुकरप्रहारेण दैत्यानां आक्रम्यताधरेणान्यास्तिधानमहातुधां स्वाहा केशान्पाटयामसरखैकोष्ठानिकेतरे तथा तरप्रहारेण शिरां च कृतवान् पृथक् स्वाहा विच्छिन्नभोजकृतापरे पपोचरिधर्मकोष्ठादन्येषां जगेतर स्वाहा क्षणेन तत्त्वं सर्वं क्षयितं महात्मना तेन स्वाहा श्रुत्वा देव्या निहतं धूमलोचनं बलं कक्षे केशरिनाथ स्वाहा शुकोपदैत्याधिपति शुम्भः प्रस्फुरिताधरः आज्ञापयामास सततं चण्डमुण्डोमः स्वाहा हे चण्ड हेमुण्डबलैर्गोभिः परिवारितो तत्र गच्छति गत्वा साधुमा नियतालघु स्वाहा केशेष्वागुश्रीमद्भावायुः संशुरयुधे
तदा शेषा विधैः सर्वे विधः पितां स्वाहा तस्यां हतायां दुष्टायां सिंहे कटिपादे शीघ्रमागम्यतां बद्धाग्निपा तामथां पितां स्वाहा रेणुवार्पणमस्तोर्नमश्चिलिगाय ओं क्लीं श्रीवाच स्वाहा आज्ञप्तास्ते ततो दैत्याचन्न पुण्डपुरोगमः चतुरङ्गबलोपेतायुर्भिदिताय धा स्वाहा तदुत्ते ततो देवी विशद्धा सामवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे भातिकाञ्जने स्वाहा ते दुष्ट्वातां समादातुमुद्यमञ्चक्रुत्यताः आकृष्टचापासधरास्तथान्य तस्मै मगा स्वाहा तत्कोपनकारो तेन पिता कानदी पृथ्वी कोपेन तस्य वदनं मशीवर्णमभूता स्वाहा भ्रुकुटीकुटिलात्तस्यार्वाणफलकान्तुकं कालीकरालवदानिष्क्रान्तास्पश्नि स्वाहा विचित्रखट्वाङ्गधरामरमालायुधुना दीर्घकर्मपरिधानष्टमांसादिभिर्वा स्वाहा अतिविस्तारोदानिष्क्वा लग्नभिघ्ना निमग्नारक्तमीनानादा पुष्टिमुखा स्वाहा सामेकेनाभिमुक्ता घातयन्ति महापुरा सैन्ये तत्र स्वराजी नाम भक्षेदुर्गलं स्वाहा पाष्टिग्रह कुजग्रह यदक्षात्मता समादाये कहते दुखे क्षेपवारधान स्वाहा तथैवजहंत्रवेदकं प्रार्थनाभः निक्षिप्यवक्त्रदशलेखनवयद्यतिभैरवं स्वाहा एकं विग्रह केशे शुक्लीवाजापरं पादेनाक्रमदेवा निमरसा निमवच्छेत् स्वाहा तैर्मुक्तानि शस्त्राणि महाप्राणिधात्रैः मुखेन जग्रावशादशनेन मथिदाति स्वाहा बलिनां तद्बलं सर्वपुराणां ममर्दाभक्तेत्यान्यान्यां च तार्यतथा स्वाहा असिना निहता केचित् खट्वागताः जयपुरुना समुद्रादन्ता ग्राभिहता स्वाहा क्षणेन तद्बलं सर्वम् असुराणां निपादितं दृष्ट्वा चण्डोभिद्रवताङ्काले मुनिभिष्णां स्वाहा सर्वशे महाभीमे भीमा चिन्तामहः छादयामाग्रेशमुण्डः क्षिप्रे सहस्रः स्वाहा नानि जग्राण्येकादशमानानि तन्मुखं बुभुरिथार्किविद्वान् सुबोधनोतरं स्वाहा ततो जहादादृशा भीमं भैरवनादि कालीकरालोक्रान्तदुर्दर्शधर्मो स्वाहा उत्थायं महाजम्भं देवी चण्डमधावतः गृहीत्वाचास्य केशे शिरस्तेनासिनाच्छनत् स्वाहा अथमुण्डो विधावतां स्वाचण्डनिपादितं तमप्यपादयद्धूमो साक्षात्गाभिहतं स्वाहा हाताशेषं तुलसीन्द्रष्ट्वा चण्डनिपादितं उन्नतं महावीर्यं भेजभयातं स्वाहा शरश्चण्डस्य काली च गृहीत्वा मुण्डमेव चाप्राः प्रदण्डाटः सविश्रमध्येत्तिकां स्वाहा मया तवात्र भगवतो चण्डमुण्डो महापशु विद्येज्ञे स्वयंशुम्भन्यशुम्भञ्चः स्वाहा ऋषिरुवाच स्वाहा तावानितो दृष्ट्वा चण्डमुण्डो महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकावच स्वाहा यस्मात् चण्डं च मुण्डं च गृहीत्वा कौकाग्रा चामुण्डेतो लोके ख्याता देवभविष्यति स्वाहा ओं नमश्चिलिकाय ओं क्लीं ऋषिरुवाच स्वाहा चण्डे जनिते दैत्य मुण्डे च विपादिते बहुलेषु सैन्ये चुक्षिते स्वश्रेष्ठ स्वाहा ततः कोपराधिचेता शुम्भप्रतापानुद्योगं सर्वसैन्यानां दैत्यानां मरुदेशः स्वाहा अद्य सर्वबलैर्दैत्या षडशीतुर्धायुधा कम्बूनां चतुर्शीतिर्विद्यां समृप्ता स्वाहा कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वेशतङ्कुलानि धौम्राणां निर्गच्छन्तु माध्या स्वाहा कालका बहुहृदामव्या कालकेयास्थासुराः युद्धाय सिद्ध्या त्वता स्वाहा इत्याज्ञाप्यादर्पतिशुम्भो भैरवजातः निर्जगां महातेन्द्रहत्रैर्बहुभिर्मुक्त स्वाहा आयान्तञ्जनिका दृष्ट्वा तत्सेनवदभीष्यास्वने पूर्यामास धरणे युगनान्तरं स्वाहा ततः सिंहो महानादमति उक्तवान् कृपा घण्टास्वरेण तन्नादमुदिका चौमुहे स्वाहा धनुर्ज्यासिंह घण्टानां नादा पूर्जतिमुखा निनादैर्भैष्णैकालिद्यविष्टायता स्वाहा तन्निनादमुपसृज्यदैत्यसैन्यैश्चतुर्दशं देवी सिंहस्थाकानि सर्वशैः परिवारिता स्वाहा भूयश्चेच्छाम्यहं श्रोतुमृतबीजनिपाते चकार शुम्भो यत्कर्मणि स्वाहा अर्जुर्वाच स्वाहा चकार गोपमुद्रमृतबीजनिपाते शुम्भादुनं शुम्भचहते शून्येष्टावे स्वाहा हन्यमानं महासैन्यविलोक्यामरसमुद्वहन् अभ्यधावं शुम्भोत्तमुख्या पुरुषेण या स्वाहा तस्याकृतस्तथा पृष्ठे पार्श्वयोष्टमहासुरः सन्दष्टौक्षपटाः क्रुद्धा अन्तुं देवी उपाय स्वाहा आदिगा महावीर शुम्भः सौलेभ्यः निहन्तुं युद्धन्तुमात्र स्वाहा ततो युद्धमदेवादि देव्या कुम्भनिषुभ्योः शरवसमेघयोः स्वाहा चिक्षेत स्वाहा उत्पत्त्य च प्रकृत्यो चेद्देवी निग्रमास्थितः तत्राभिसामनाधारायुधे देवीका स्वाहा नियुद्धं खेदादित्य चण्डिकाप्रथमं सिद्धं स्वाहा ततो नियुद्धं सुकृत्वा तेनापिता तावत्पाद्य भ्रामयामदुच्य धरणीतले स्वाहा सक्षित्वधरणीं प्राप्त दृष्टिबुद्धिविवेकितः साभ्यधावदुष्टात्मा चण्डिकाधने छया स्वाहा तमायान्तं ततो देवी ततो देशजने सैन्यगत्या उपादयामास विद्वा सूर्यवक्षि स्वाहा जगदानुपादोद्यं देवी तुलाकृष्टः चालयन् सकलां पृथ्वीं साब्धिर्दीपां करोतां स्वाहा तत्प्रसन्नमखिलमहते तस्मिन् जगत्स्वास्थ्यपतिवां निर्मलं चाभवन् स्वाहा उत्पादवेधा स्वर्गाय प्रागात्मुक्तेषं सरितो मार्गवाहिनी तथा सत्रवादे स्वाहा तपो देवगणा सर्वे हर्षधर्मान् स्वाहा बभूवन्हेतस्मिन्धर्वादे स्वाहा अवादेव तथैवान्येन ततश्चाप्तरो गणाः बहु पुण्यास्थावता सुप्रभो दिवाकर स्वाहा
जज्ज्वलश्चाग्निशान्ता शान्तादिजनित सुना स्वाहा ऋतुपार्पणमस्तु। ओम नमः चंडिकाय ओम क्लीं दुर्वा स्वाहा देव्याः देवप्रमहासुरेन्द्रे सेन्द्रासुरावनितोतमास्ता कात्यायनी तुष्टभृष्टलाभाद्विका शुक्राद्विकाशिता शास्वाहा देवी प्रसीद देवी प्रपन्नाथ हरे प्रसीद प्रसीद माता दुर्गा किलस्या प्रसीद विश्वेश्वरीपाय संतमे श्रीदेवी चराचरस्य स्वाहा आधारभूतादिकटस्तमेका मही स्वरूपेण तस्थिता देवपां स्वरूपस्थितया वेदलाप्याय कृत्समलङ्घ्य स्वाहा त्वं वैष्णवी शक्तिरनंत विद्या विश्वस्य बीजं परमात्मा माया समूहाय तन्देवी समस्तमेत त्वं वै प्रसन्ना भूमिर्देह स्वाहा विद्या समस्ता स्तवदेव भेदा स्त्री समस्ता सकला जगत्सु त्वयि विद्या पूर्णं वेद काले स्तुतिस्तुभ्य परापरोक्ति स्वाहा सर्वभूता इदा देवी स्वर्ग भुक्ति प्रदाय त्वं स्तुता सुदे गावा भवन्त परमोक्ति स्वाहा सर्वस्य बुद्धि रूपेण धनस्य हृदयं सुदे स्वर्गापवर्गदे देवी नारायण नमोस्ते स्वाहा कला काष्ठा रूपेण नाम प्रदाय विश्वस्य परतो शक्ते नारायण नमोस्ते स्वाहा सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायण नमोस्ते स्वाहा सृष्टि स्थिति विनाशानां शक्तिभूते सनातने गुणाश्रिये गुणमये नारायण नमोस्ते स्वाहा शरणागतिनाथपरित्राणपरायणे सर्वस्यार्थे हरे देवी नारायण नमोस्ते स्वाहा हंसयुक्तमानस्थे ब्रह्माणि रूपधारिणि कौशाम्भाक्षरिके देवी नारायण नमोस्ते स्वाहा त्रिशूलचन्द्रायुधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायण नमोस्ते स्वाहा भुजूर्कुकुटुम्बे महाशक्तिधरे नखे कौमारी रूपसंस्थाने नारायण नमोस्ते स्वाहा शंखचक्र गदाशान्य गृहीत ब्रह्माजय प्रसीद वैष्णवी रूपे नारायण नमोस्ते स्वाहा गृहीत ब्रह्माचक्रे रौद्रो धृतवसुंधरे वराहरूपे शिवे नारायण नमोस्ते स्वाहा नृसिंहरूपेण गृहणं दैत्यानुकृतोद्यमे त्रैलोक्यत्राण सहिते नारायण नमोस्ते स्वाहा किरीटिन महाविद्ये सहस्रनयनोज्ज्वले उत्तरप्राण हरे चैत्र नारायण नमोस्ते स्वाहा शबदूती स्वरूपेण हर दैत्य महाबले घोररूपे महारावे नारायण नमोस्ते स्वाहा दंष्ट्रागरालवदने शिरो मालाभूषणे चामुण्डे मुण्डमथने नारायण नमोस्ते स्वाहा लक्ष्मीते महाविद्ये स्वधे पुष्टिस्वधे ध्रुवे महारात्रि महाविद्ये नारायण नमोस्ते स्वाहा मेघे सरस्वरे भुजिभावितां देहिते तद्विदेशे नारायण नमोस्ते स्वाहा सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्त्रे प्रियभूत्राय नमोस्ते स्वाहा एतत्ते वदनं सौम्यं लोचनं त्रैभुजं पादरसर्वदीभ्यः कात्याय नमोस्ते स्वाहा ज्वालाकरालवत्युग्रवशेषा सर्वभूतं तुषूलं पातुनभीकर भक्तकाले नमोस्ते स्वाहा हिनस्तिदैत्यतेजासुचरिता पुण्यादिकाघण्टापादनदे पापे भ्रमस्ता स्वाहा असुरासुर्वसापङ्गत्यत्तस्य क्रोधुराशुभाय खड्गो भूतदिते त्वामदा स्वाहा रोगानशेषानपहंतुष्टाष्टादिकामां सकलानभीष्टाकलामाष्टानां नैकन्दनानां समाष्टाख्यात्रेषां प्रियां स्वाहा एतत्कथयन् कथरन्तयाति धर्मद्विषान्ते महासुराणां रूपैर्णके बुधात्मके तत्सर्वोधिकान्यास्वाहा विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु च कातन्या महत्त्वकर्ते महाअन्धकारे विभ्रामयत्येतद् विश्वं स्वाहा रक्षां चक्रोदेशा जनागारियोदस्युगलानेत्रा दावान्वयतस्थाभिमध्ये तत्रस्तात्वं परिपासु विश्वं स्वाहा विश्वेश्वरत्वं परिपासु विश्वेशवन्द्या भवति भवति विश्वात्रियाय तैभक्तिरं रास्वाहा देवप्रसीद परिपालयेन भीतोऽथा सूरवधा दधुरीव सद्या पापान् सर्वजगतां प्रशमसा भगवती चण्डिका चण्डविक्रमा स्वाहा पश्यतामेव देवानान्तरिवाङ्गीका देवीदेवा लीलाशिका स्वाधिकारान्यथा स्वाहा जगद्विध्वंसन्दस्विन्महोत्रे त्वविक्रमे ऋषिभेदमहावेदेशा पातालमायि स्वाहा एवं भगवती देवी साधिकाय महत्तमः सम्भूरिते भूतजगतः परिपालनं स्वाहा तये तन्मः किलविषं तये विश्वं प्रसूयिते साजादिदादिगुणान्विताविध्यन्ते स्वाहा व्याप्तव्यत्कलब्रह्माण्डं मन्देश्वरा महाकाल्या महाकाले महामारी स्वरूपया स्वाहा सैर्गा प्रवेशते तायि महागन्धं प्रविप्याम स्वाहा महाकालित्वात्मने महाकालित्वात्मने वशुपुरित्वां स्वाहा वायुत्वात्मने लोकमुरित्वां स्वाहा परं तैजस्त्वात्मने लोकमुरित्वां स्वाहा मरुत्वात्मने अमृतोपहारमेदेतु स्वप्यां स्वाहा शमशक्त्यात्मने मनसा ताम्बूल सर्वदाभुजां स्वप्यां स्वाहा न्यायशक्ति सप्तशती होमेन भगवान सर्वात्मश्री सजी परमेश्वर देवतासु परमेश्वरार्पणमस्तु यदस्य कर्मणोच्चरे द्वान्यो महाकर्मोत्तिष्ठस्य चतुर्द्वान् सर्वबुद्धसृष्टकल्पोतङ्कुरोतु अग्नये सृष्टकृतये स्वाहा Hari Om, respected viewers, now completed today's schedule, the Mahavidya 6th series